श्री आञ्जनेयमङ्गलाष्टकं गौरीशिववायुवराय आञ्जनीकेसरीसुताय च अग्निपञ्चकजाताय आञ्जनेयाय मङ्गलं वैशाखे मासीकृष्णायां दशम्यां मन्दवासरे पूर्वाभाद्रप्रभूताय आञ्जनेयाय मङ्गलं पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय आञ्जनेयाय मङ्गलम् सुवर्छलाकळत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय आञ्जनेयाय मङ्गलम् दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय आञ्जनेयाय मङ्गलं करुणारसपूर्णाय फलापूपप्रियाय च माणिक्यहारकण्ठाय आञ्जनेयाय मङ्गलं भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय आञ्जनेयाय मङ्गलम् रम्भावनविहाराय ताड्बन्धुपुरवासिने सर्वलोकैकनाथाय आञ्जनेयाय मङ्गलम् इति स्तुत्वा हनुमन्तं नीलमेघो